वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पवित्र नविचर्षणिः यः वनस्पतिभ्यो अभिसम्भृतं पयाः अन्नयिषमोऽब्जन्वमरुतस्सज्ञारभाना अश्मज्ञस्ते त्वन्मये तवोऽब्जं विष्मस्तं ते सुगृच्छतो इमामे अग्नयिष्टगाधेन वसन्ते काच दश दश च शतं च सहस्रं चायुतं जनयुतं च अर्बोधं जन्यात्बोधं च समुद्रश्च मध्यं चान्तश्च परार्धश्च एतामे अग्नयिष्टगाधेन वसन्तमुत्रामुष्मिन् लोके ऋतवस्था ऋता वृथा ऋतुष्ठा स्था ऋता वृधाः
घृतश्च्युतो मधुश्च्युतो विराजो नाम कामदुग्धा अक्षेयमाणाः समुद्रस्य त्वावकयाज्ञापरयामसे पावको अस्मभ्यज्ञ शिवो भवा हिमस्य त्वा जरायुणाज्ञापरयामसे पावको अस्मभ्यज्ञ शिवो भवा अपज्मन्नुपवेतसेवतरणदेष्वा अग्नेः पित्तमपामसि मण्डो गिताभिरागहि सेमन्नो यज्ञं भगवार्नग् शिवं क्रुध्ये अपामिदन्ययनग् समुद्रस्य निवेशनम् अन्याग्नस्ते अस्मत्तापं दहतयः पावको अस्मभ्यज्ञ शिवो भवा अग्नेः पावकरोचषा मन्द्रया देवजिह्वया आदेवान् वक्षयक्षे च स नः पावकदे देवाग्ने देवां इह वः उपायज्ञज्ञ हविश्च नः पावकया यश्चितयन्त्या कृपाक्षामण्डरुचौषसो न भानुना तोर्वन्नयामन्नेतशस्य नोरनायो घृणेन तादृशा नो अजराः नमस्ते हरसे शोचिषे नमस्ते अस्त्वर्चिषे अन्याग्नस्ते अस्मत्तापं दहेतयः पावको अस्मभ्यज्ञ शिवो भवा निषदेवेळप्सुषदेवेड्बारिषदेवेड्बानसदेवेड् स्वर्विदेवेड् ये देवा देवानां यज्ञिया यज्ञियानाग् संवत्सरे नमुपभागमासते आहुतादो हविषो यज्ञ अस्मिन् स्वयं पिबन्तु मधुनो घृतस्य ये देवा देवेष्वधे देवत्वमायिन्य ब्रह्मणः पुर एतारो अस्य एभ्यो नरते पवते धाम किञ्चन नते दिवो न पृथिव्या अधिस्नुषो प्राणदा अपानदा व्यानदा वर्चोदा परिभोक्ताः अन्याग्नस्ते अस्मत्तापं दहेतयः पावको अस्मभ्यज्ञ शिवो भवा अग्नस्तिग्मेण शोचिषाया सद्विश्वन्यत्रिणम् अग्निर्नो वनुते रयं ययिमा विश्वा भुवनानि जुह्वदिशिर्होतान्यसेदत् पितानाः स आशिषा द्रवेण मिच्छमानः प्रथमच्छद्वारां आविवेश यज्ञस्वेदासेदधिष्ठानमारम्भानं गतमस्वित्कथासेत् यतो भूमिं जनयन् विश्वकर्मा विद्यामौर्णान्महिना विश्वचक्षाः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्मात् संबाहुभ्यां धमादिसम्पतत्रैर्द्या वा भूमे जनयन् देवयकाः यज्ञस्वद्वनाङ्गौषवृक्षाशयतो या वा पृथिवे निष्ठतक्षोः मनीषिणो मनसा पृच्छते दुदद्यदध्यतिष्ठत् भुवनानि धारयन् ताते धामानि परमानि यावमाया मध्यमा विश्वकर्मन्नुते मां शिक्षा सखेभ्यो हविषस्वधाव स्वयं यजस्वदन्वं प्रधानः वाचस्पतिं विश्वकर्माणमूतये मनोजुवं ध्याहो वेमा स न विश्वानि हवनानि जोषद्विश्वशम्भो तवसे साधुकर्मा विश्वकर्मन् हविषा वां वृधान स्वयं यजस्व पृथिवी मुदद्याम्
मुख्यं वन्ये अभितः सपत्ना इहास्माकं मघवा सूर्यरस्तो विश्वकर्मन् हविषावर्धनेन त्राता रवीन्द्रमकृणोरयुध्यं तस्मै विषसमानमन्तपूर्विनयमुद्रा विहव्यो यथा सत् चक्षुषः पिता मनसा हि धीरो घृतमेन अजनन्नं नामाने यदेदन्ता अददृहन्त पूर्व आदित्या वा पृथिवे अप्रथिताम् विश्वकर्मा विमानात् विहाय दाता वेदाता परमोदसन्द्रक तेषाः मिष्टानि समिषामदन्ते तत्र सप्तऋषेन् पर एकमाहो नः पिता जनिता यो वेदाता धामाः निवेद भुवनानि विश्वा यो देवानान्नामधा एक एव तज्ञासं प्रश्नं भुवनायन्त्यन्या त आयजन्तद्रवेण ज्ञासमस्मार्षयः पूर्वे जरितारो न भूनाम् असोर्ते सोर्ते रजसि निषत्य भूतानि समग्रन्मन्यमाने परो दिवा परयेण पृथिव्या परो देवेभिरसोरैर्यदस्ते कज्ञस्वद्गर्भं प्रथमं दध्र आपो यत्र देवाः समपश्यन्त पूर्वे तमेद्गर्भं प्रथमं दध्र आपो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभा अध्येकमर्पेत यस्मिन् विश्वानि भुवनानि तस्थः न तं वेदाधय इमा जजानान्यद्विष्मागमन्तारं बभूव निहारेण प्रावृता जल्प्या च सुतृप उग्धशासश्चरन्ते विश्वकर्माह्यजनिष्ठदेव आदित्यं धर्वो अभवद्वितीयः तृतीयः पिता जनितौषधीनामपाङ्गर्भं यदधात् पुरुत्रा आशुशिषाः नो वृषभो न भीमो घनक्षोभनश्चर्षणीनां सङ्क्रन्दनो निमिष एकवीरशतज्ञसेना अजयत्साकमिन्द्राः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्साहध्वयुधो नरयिषो हस्तेन कृष्णा स यशो हस्ते सनेशङ्गभर्वशे सज्ञ स्रष्टा स युध इन्द्रो गणेन सज्ञसृष्टजत्सोमपाबाहुषद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परेदीयारथेन रक्षोः मित्रा अपबाधमानः प्रभञ्जन् सेना प्रवृणो युधाजयन् अस्माकमेध्यवितारथानां बलवेज्ञायस्थवेरः प्रवेरः सहस्वान् वाजे सहमान उग्रः अभिवेर अभिसत्त्वा सहोजा येत्रमिन्द्ररथमातिष्ठ गोविद गोत्रभेदं गोविदं वज्रबाकुञ्जयन्त मज्मप्रमृणन्त मोजसा इमग् स जात अनो वीरयध्वमिन्द्रज्ञ सखायो अनो सज्ञरभध्वम् अभिगोत्राणि सहसा जाहमानो
दयो वीरशतमन्युरिन्द्राः दोश्च वनः प्रदनाशाळभ्योऽस्माकज्ञ सेव्रतेन ताङ्गोहतमससा ताङ्गोहतमसा पवर्ते यथा अन्यो अन्यन्न जानन् यत्र बाणाः सम्पदन्ति कुमारविशिखा एव तन्न इन्द्रो बृहस्पतिरदेते शर्मा यच्छतु विश्वाः शर्मा यच्छतु वर्माणि ते वर्माणाच्छादयामि सोमस्त्वा राजा मृतेनानो वस्ताम् पुरोर्वरेयो वरुणस्ते कृणोतु जयन्तन्त्वानो देवामादन्तु उदेनमुत्तरान्नयाग्नेघृतेनाहुता रायस्पोषेण सज्ञसृज प्रजया जबहुङ्कृधि इन्द्रेमं प्रातरान्नायस जातानामसद्भुति समें वर्चसा सृज देवानां भागदा आसत् यस्य कुर्मो गृहे हविस्तमग्नवर्धयात्वं तस्मै देवा अधिब्रवन्नयं च ब्रह्मणस्पतेः उदत्वा विश्वे देवा अग्ने भरन्तु चित्तेभिः स नो भव शिवस्त्वग्ने सुप्रदेको विभावसः पञ्चदिशो देवेर्यज्ञमवन्धु देवी तपामादिन्द्वर्मतिं बाधमानाः रायस्पोषे यज्ञपतिमा भजन्ते रायस्पोषे अधि यज्ञा अस्तात् समेध्ये अग्ना अधि मामहन उग्धपत्रयेभ्यो गृभीतः तप्तं घर्मं परिगृह्यायजन्तोर्जायद्यज्ञमयजन्त देवाः देव्याय धर्त्रे जोष्ट्रे देवश्रे श्रीमाना शतपयाः परिगृह्य देवा यज्ञमायन् देवा देवेभ्यो अध्वर्यन्तो अस्थः वेतज्ञ हविष्यमितज्ञ शमिता यजध्ये तुरेयो यज्ञो यत्र हव्यमेते ततो वाका आशिषो न जुषन्ताम् सूर्यरश्मिर्हरे केशः पुरस्तात् सविता ज्योतिरुदयाम् अजस्रं तस्य पूषा प्रसवे याति विद्वान् सम्पश्यन् विश्वा भुवनानि गोपाः इमान एष दिवो मध्य आस्तापप्रिवान् रोदसे अन्तरिक्षं स विश्वाचेरभिचक्रे घृताचेरन्तरा पूर्वमपारञ्च केतुम् उक्षा समुद्रो अरुणस्व पर्णः पूर्वस्य योनिं पितुराविवेश मध्ये दिवो निहेतः पृश्निरश्मा विचक्रमे रजसस्पात्यन्तौ इन्द्रं विश्वावेवृधन् समुद्रव्याच सङ्गिराः रथेतमग्नरथेनां वाजानाज्ञसत्पातिं पतिं देवहोर्यज्ञः च वक्षत्सुम्नहोर्यज्ञः च वक्षत् यक्षादग्निर्देवो देवा च वक्षत् वाजस्य मा प्रसव उद्ग्राभेणोदग्रभेत् अधा सपत्नानिन्द्रो मे निग्राभेणाधराम् अकः उद्ग्राभं च निग्राभं च ब्रह्म देवा अविवृधन् अधा सपत्नानिन्द्राग्ने मे विशोचेनान्यस्यताम् क्रमध्वमग्निनानाकमुख्यज्ञहस्तेषु बिभ्रतः दिवस्पृष्टज्ञ स्वर्गत्वा मिश्रा देवेभिराध्वम् प्राचीमनोप्रदेशं प्रेहे विद्वानग्नेरग्ने पुरो अग्निर्भवेह
विश्वाशादिद्या न विभाष्योर्जन्नो देहे द्विपदे चतुष्पदे पृथिव्या अहमुदन्तरिक्षमारोहमन्तरिक्षाद्दिवमारोहम् दिवो नाकस्य पृष्ठात् स्वर्ज्योतिरगमहम् स्वर्यन्तो नापेक्षन्त आद्याज्ञरोहन्तिरोदसे यज्ञय विश्वतोद्धारज्ञ सुविद्वाज्ञसोमिते निरे अग्ने प्रह प्रथमो देवयताञ्चक्षदेवानामुतमर्त्यानाम् यक्षमाणा भृगोभिः सजोषा स्वर्यन्त यजमाना स्वस्ति तत्तोषासा समानसा विरोपेधापयेते शुशुमे कज्ञसमेचे याभाक्षमा रुक्मा अन्तर्विभाति देवा अग्न्यं धारयन्द्रविनोदोः अग्ने सहस्राक्षशतमूर्धं छदन्ते प्राणाः सहस्रं यानाः त्वज्ञसाहस्रस्य राय ईशिषे तस्मै ते विधेमवाजाय स्वाहा स्वपर्णासि गरुत्मान् पृष्ठे पृथिव्यासेता भासान्तरिक्षमा प्रणज्योतिषा दिवमुत्तभानतेजसा देश उद्रगः आजुह्वानः सुप्रत्येकः पुरस्तादग्ने स्वयोनिमासेद साध्वया अस्मिन् सधत्थे अध्युत्तरस्मिन् विश्वे देवाय च मानश्च सेदतः सावितुर्वरेण्यस्य चित्रामाहं वृणे स्वमतिं विश्वजन्याम् यामस्य कन्वो अदोहत्प्रपीनाग्नसहस्रधारां पयसा महेन्द्रां विधेमते परमे जन्मन्नग्न विधेमस्तमैरवर स्वधस्थे यस्मात् योनेरुदारे धाय चेतं व्रत्वे हवेग्नहे जुहुरे समिद्धे प्रद्धो अग्नेदेः पुरोनोजस्रया सोर्म्याय वेष्ठा त्वाग्नेशस्वन्द उपायन्ति वाजाः अग्नेतमद्याश्वन्नस्तोमे क्रतुन्न भद्रज्ञहृदि स्पृशम् हृद्यामात ओहेः चित्यञ्जुहोमि मनसा घृतेन देवा इहागमन् वेदिहोत्रारुता वृधाः पद्य विश्वस्य भूमनो जुहोमे विश्वकर्मण विश्वाहादाभ्यज्ञ हविः सप्तते अग्ने समेधः सप्त जिह्वा सप्तर्षय सप्तधाम प्रियाणे सप्तहोत्रा सप्तधात्वा यजन्ते सप्तयोनिराप्रणस्व घृतेन स्वाहा शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिष्माग्नश्च शुक्रश्च ऋतपाश्चात्यग्नः एद्रञ्चान्याद्रञ्च सद्रञ्च प्रतिसद्रञ्च मितश्च सम्मेतश्च सभाराः ऋतजिच्च सत्यजिच्च सेनजिच्च शोषेणश्च अन्ते मित्रश्च दूरे अमित्रश्च गणः ऋतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधारयः एदृक्षास एतादृक्षास ओषुणः सदृक्षास प्रति सदृक्षास एतना नितासश्च सम्मेतासो न अद्य सभारसो मरुतो यज्ञ अस्मिन् स्वतः वाग्नश्च प्रघासी च सान्तपनश्च गृहमेधि च त्रेले च शाके च ज्येषे
इन्द्रं देवेर्विशो मरुतो नो वर्त्मानो भवन्यथेन्द्रं देवेर्विशो मरुतो नो वर्त्मानो भवन् एवमिमं यजमानं देवेश्च विशो मानुषेश्चानो वर्त्मानो भूयासुः। ओम द्विष्मः यः च नः द्वेष्टि तं वः जम्भे दधामि आयो त्वा आसन्ने सादयामि अवतः छायायां नमः समुद्राय नमः समुद्रस्य चक्षसे परमेष्ठी त्वा आसादयतु दिवः पृष्ठे व्यचस्वतीं प्रथस्वतीं विभूमतीमिति विभूमतीं प्रभूमतीमिति प्रभूमतीं परिभूमतीमिति परिभूमतीं दिवं यच्छा दिवं दृगंहा दिवं मा हिगंसीः विश्वस्मै प्राणायेति प्राणाय अपानायेत्यप अनाय व्यानायेति वि अनाय उदानायेत्युत अनाय प्रतिष्ठाय इति प्रतिष्ठायै चरित्राय सूर्यः त्वा अभीति पातु मह्या स्वस्त्या छर्दिशा शन्तमेनेति शन्तमेनातया देवतया अंगिरस्वत् ध्रुवा सीदा प्रोथत् अश्वः नायवसे अविश्यन् यदा महः संवरणादिति संवरणात् व्यस्थादिति वि अस्थात् आत् अस्या वातः अन्विति वाति शोचिः अधा स्म ते व्रजनं कृष्णम् अस्ति अग्निः मूर्धा दिवः ककुत् पतिः पृथिव्याः अयम् अपां प्रेतागुंसि जिन्वति त्वाम् अग्ने पुष्करात् अधीति अथर्वा निरिति अमन्थता मूर्धः विश्वस्य वाघतः अयम् अग्निः सहस्रिणः वाजस्य शतिनः पतिः मूर्धा कविः रयीणाम् भुवः यज्ञस्य रजसः च नेता यत्र नियुद्भिरिति नियुतभिः सचसे शिवाभिः दिवि मूर्धानं दधिषे स्पर्शामिति सुवः सां जिह्वाम् अग्ने चकृषे हव्यवाहमिति हव्यवाहम् अबोधि अग्निः समिधेति सम इधा जनानां प्रतीति धेनुम् इव आयतीमित्या आयतीम् उषासं यह्वाः इव प्रेति वयाम् उज्जिहाना इत्युत जिहानाः प्रेति भानवः सिस्रते एनाकम् अच्छा अवोचामा कवये मेध्याय वचः वन्दारो वृषभाय वृष्णे गविष्ठिरः नमसा स्तोमम् अग्नौ दिवि इव रुक्मम् अर्व्यञ्चम् उर्व्यञ्चम् अश्रेत जनस्य गोपा इति गोपाः अजनिष्टा जागृभिः अग्निः सुदक्ष इति सुदक्षः सुविताय नव्यसे घृतप्रतीक इति घृता प्रतीकः बृहता दिवि स्पृशेति दिवि स्पृशा द्युमदिति द्युमत् वीति भाति भरतेभ्यः शुचिः त्वाम् अग्ने अंगिरसः गुहा आहितम् अन्विति अविन्दन् शिश्रियाणं वने वन इति वने सह जायसे मध्यमानः सह महत् त्वाम् आहुः सह पुत्रम् अंगिरः यज्ञस्य केतुं प्रथमम् पुरोहितमिति पुरोहितम् अग्निं नरः त्रिशधस्थ इति त्रिसधस्थे समिति इन्धते इन्द्रेण देवैः सरथमिति सारथम् सह बर्हिषि सीदत् नीति होता यजथाया सुक्रतुः त्वां चित्रश्रवस्तमेति चित्रश्रवः तमाहवन्ते विक्षुजन्तवः शोचिष्केशमिति शोचिः केशं पुरुप्रियेति पुरुप्रिया अग्ने हव्याय बोढवे सखायः समिति वः सम्यञ्चम् इशम् स्तोमं च अग्नये परिशिष्ठाय क्षितीनाम् ऊर्जः नप्त्रे सहस्वते सगं समिति सं इत युवसे वृषन् अग्ने विश्वानि अर्यः इडः पदे समिति इध्यसे सह नः वसूनि
एति भरा एना वह अग्निं नमसा ऊर्जः नपातम् एति हुवे प्रियं चेतिष्ठम् अरतिं स्वध्वरमिति सु अध्वरं विश्वस्य दूतम् अमृतं सह योजते अरुषः विश्वभोजसेति विश्वभोजसा सह दुद्रवत् स्वाहुत इति सु आहुतः सुब्रह्मेति सुब्रह्मा यज्ञः सुशमीति सुशमी वसूनां देवं राधः जनानाम् उदिति अस्या शोचिः अस्तात् आजुह्वानस्य मीढुषः उदिति धूमासः अरुषासः दिवि स्पृश इति दिवि स्पृशः समिति अग्निम् इन्धते एरः इन्द्रेण देवैः सरथमिति सारथं सह बर्हिषि सीदत् नीति होता यजथाया सुक्रतुरिति सुक्रतुः त्वां चित्रश्रवस्तमेति चित्रश्रवः तमाहवन्ते विक्षुजन्तवः शोचिष्केशमिति शोचिः केशं पुरुप्रियेति पुरुप्रिया अग्ने हव्याय बोढवे सखायः समिति वः सम्यञ्चम् इशम् स्तोमं च अग्नये परिशिष्ठाय क्षितीनाम् ऊर्जः नप्त्रे सहस्वते सगं समिति सं इत युवसे वृषन् अग्ने विश्वानि अर्यः वसूनां देवं राधः जनानाम् उदिति अस्या शोचिः अस्तात् आजुह्वानस्य मीढुषः उदिति धूमासः अरुषासः दिवि स्पृश इति दिवि स्पृशः समिति अग्निम् इन्धते नरः अग्ने वाजस्य गोमत इति गोमतः ईशानः सहसः यहो इति अस्मे इति धेहि जातवेद इति जातवेदः महीश्रवः सः इदानः वसुः कविः अग्निः ईडेन्यः गिरा रेवत् अस्मभ्यमित्यस्माभ्यम् पुर्वणीकेति पुरु अनीकादिदिः क्षपः राजन् उतात्मना अग्ने वस्तोः उत उषसः सः तिग्मजम्भेति तिग्मा जम्भा रक्षसः दः प्रति एति ते अग्ने इधीमहि द्युमन्तमिति द्युमन्तं देवा अजरं यत् स्यात् ते पणीयसि समिदिति सम् इत दीदयति द्यवि इशं स्तोतृभ्य इति स्तोतृभ्यः एति भरा एति ते अग्ने ऋचा हविः शुक्रस्य ज्योतिषः पते सुश्चन्द्रेति सुचन्द्रादस्मा विष्पते हव्यवाडितुभ्यं हूयते इशं स्तोतृभ्य इति स्तोतृभ्यः एति भरा उभे इति सुश्चन्द्रेति सुचन्द्रा सर्पिषः दर्वी इति श्रीनीशे आसनी उतो इति नः उदिति पुपूर्याः उक्थेषु शवसः पते इशं स्तोतृभ्य इति स्तोतृभ्यः एति भरा अग्ने एतम् अद्य अश्वं न स्तोमैः कर्तुं न भद्रं हृदि स्पृशमिति हृदि स्पृशं हृद्यामातय ओहैः अध हि अग्ने कर्तोः भद्रस्य दक्षस्य साधोः रथिः ऋतस्य बृहतः बभूथ आभिः ते अद्य गीर्भिः गृह्णन्तः अग्ने दाशे मा प्रेति ते दिवः न स्तनयन्ति शुष्मा आह एभिः नः अर्कैः भव नः अर्वाङ् सुवः न ज्योतिः अग्ने विश्वेभिः सुमना इति सुमना आह अनीकैः अग्निं होतारं मन्ये दास्वन्तम् वसो ओहो सूनुं सहसः जातवेदसमिति जातवेदसं विप्रं न जातवेदसमिति जातवेदसं यः ऊर्ध्वया स्वध्वर इति सु अध्वरः देवः देवाच्या कृपा घृतस्य विभ्रा अष्टिमिति विभ्राष्टिम् अन्विते शुक्रशोचिष इति शुक्रशोचिषः
आजुह्वानस्येत्य आजुह्वानस्य सर्पिषः अग्ने त्वं नः अन्तमः उत त्राता शिवः भव वरूथ्यः तं त्वा आशोचिष्ठादिदिवः सुम्नाय नूनम् ईमहे सखिभ्य इति सखीभ्यः वसुः अग्निः वसुश्रवा इति वसुश्रवाः अच्छा नक्षीद्युमत्तम इति द्युमत्तमः रयिं दः इन्द्राग्निभ्यामिति इन्द्राग्निभ्यां त्वा आसयुजेति सा युजा आयुजा युनज्मे आघाराभ्यामित्या आघाराभ्यां तेजसा वर्चसा उक्थेभिः स्तोमेभिः छन्दोभिरिति छन्दःभिः यै पोषाय जातानामिति सा जातानां मध्यमस्थेयायेति मध्यमस्थेयाय मया त्वा आसयुजेति सा युजा आयुजा युनज्मि अम्बा दुला नितत्निरिति नितत्निः अभ्रयन्ति मेघयन्ति वर्षयन्ति चुपुणीका नाम असि प्रजापतिनेति प्रजापतिना त्वा विश्वाभिः धीभिः उपेति दधामि पृथिवी उदपुरमित्युदापुरम् अन्नेन विष्टा मनुष्याः ते गोप्तारः अग्निः वियत्त इति वियत्तः अस्यां ताम् अहं प्रेतिपद्ये सा मे शर्मा च वर्मा च अस्तु अधिद्यौरित्यधिद्यौः अन्तरिक्षं ब्रह्मणा विष्टा मरुतः ते गोप्तारः वायुः वियत्त इति वियत्तः अस्यां ताम् अहं प्रेतिपद्ये सा मे शर्मा च वर्मा च अस्तु द्यौः अपराजितेत्यपराजिता अमृतेन विष्टा आदित्याः ते गोप्तारः सूर्यः वियत्त इति वियत्तः अस्यां ताम् अहं प्रेतिपद्ये सा मे शर्मा च वर्मा च अस्तु बृहस्पतिः त्वा आसादयतो पृथिव्याः पृष्ठे ज्योतिष्पतिं विश्वस्मै प्राणायेति प्राणाय अपानायेत्यपानाय विश्वं ज्योतिः यच्छ अग्निः ते अधिपतिरित्यधिपतिः विश्वकर्मे विश्वकर्मा विश्वस्मै प्राणायेति प्राणाय अपानायेत्यपानाय विश्वं ज्योतिः यच्छ वायुः ते अधिपतिरित्यधिपतिः प्रजापतिरिति प्रजापतिः त्वा आसादयतो दिवः पृष्ठे ज्योतिष्पतिं विश्वस्मै प्राणायेति प्राणाय अपानायेत्यपानाय विश्वं ज्योतिः यच्छ परमेष्ठी ते अधिपतिरित्यधिपतिः पुरोवात सनिरिति पुरोवात सनिः असि अभ्रसनिरित्यभ्रसनिः असि विद्युत्सनिरिति विद्युत् सनिः असि स्तनयित्नु सनिरिति स्तनयित्नु सनिः असि वृष्टिसनिरिति वृष्टिसनिः असि अग्नेः यानि असि देवानाम् अग्नेयानीत्यग्ने यानि असि वायोः यानि असि देवानां वायो यानीति वायो यानि असि अन्तरिक्षस्य यानि असि देवानाम् अन्तरिक्षयानीत्यन्तरिक्ष यानि असि अन्तरिक्षम् असि अन्तरिक्षाय त्वा सलिलाय त्वा आसर्णिकाय त्वा सतीकायेति सातीकाय त्वा आकेताय त्वा प्रचेतस इति प्रचेतसे त्वा विवस्वते त्वा दिवः त्वा ज्योतिषे आदित्येभ्यः त्वा रुचे त्वा भासे त्वा ज्योतिषे त्वा यशोदामिति यशः दां त्वा यशसि तेजोदामिति तेजः दां त्वा तेजसि पयोदामिति पयः दां त्वा पयसि वर्चोदामिति वर्चः दां त्वा वर्चसि द्रविणोदामिति द्रविणः दां त्वा द्रविणे साधयामि तेन ऋषिना तेन ब्रह्मणा तया देवतया अंगिरस्वत ध्रुवा सीदा
भूयस्कृदिति भूयः कृत असि वरिवस्कृदिति वरिवः कृत असि प्राची असि ऊर्ध्वा असि अंतरिक्षसदित्यंतरिक्षा सत असि अंतरिक्षे सीदा अप्सुषदित्यप्सु सत असि श्येन सदिति श्येन सत असि गृध्र सदिति गृध्रा सत असि सुपर्ण सदिति सुपर्ण सत असि नाक सदिति नाक सत असि पृथिव्याः त्वा आद्रविणे सादयामि अंतरिक्षस्य त्वा आद्रविणे सादयामि दिवः त्वा आद्रविणे सादयामि दिशां त्वा आद्रविणे सादयामि द्रविणोदामिति द्रविणः दां त्वा आद्रविणे सादयामि प्राणमिति प्राणं मे पाहि अपानमित्यपानं मे पाहि व्यानमिति विअनं मे पाहि आयुः मे पाहि विश्वायुरिति विश्वा आयुः मे पाहि सर्वायुरिति सर्वा आयुः मे पाहि अग्ने यत् ते परं हृत नामातौ एति इहि स्मितिरभावहै पाञ्चजन्येष्विति पाञ्चजन्येषु अपीति एधि अग्ने यावा आह अयावाः एवा आह उमा आह शब्दः सगरः सुमेक इति सुमेकः अग्निना विश्वाशात् सूर्येण स्वराडिति स्वराट् कृत्वा आशचीपतिः उक्तः यमः अभिषुत इत्यभिसुतः अपूत्पा इत्यपूतापाः आधूयमान इत्याधूयमानः वायुः पूयमानः मित्रः क्षीरश्रीरिति क्षीराश्रीः मन्थी सक्तुश्रीरिति सक्तुश्रीः वैश्वदेव इति वैश्वदेवः उन्नीत इत्युत नीतः रुद्रः आहुत इत्याहुतः वायुः आवृत्त इत्यावृत्तः नृचक्षा इति नृचक्षाः प्रतिख्यात इति प्रतिख्यातः भक्षः आगत इत्यागतः पितृनात् नाराशगंसः असुः आत्तः सिन्धुः अवभृथमित्यवभृथम् अवप्रयन्नित्यवप्रयन् समुद्रः अवगत इत्यवगतः शैलः प्लुत इति प्राप्लुतः सुवः उदृचमित्युतुर्चम् गतः कृत्तिकाः नक्षत्रम् अग्निः देवता अग्नेः रुचः स्था प्रजापतेरिति प्रजापतेः धातुः सोमस्य रुचे त्वा आरुचे त्वा आद्युते त्वा
भासे त्वा ज्योतिषे त्वा संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्निस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः रोहिणी नक्षत्रं प्रजापतिरिति प्रजापतिः देवता मृगशीर्षमिति मृगशीर्षं नक्षत्रं सोमः देवता आर्द्रा नक्षत्रं रुद्रः देवता पुनर्वसु इति पुनः वसु नक्षत्रम् अदितिः देवता दिश्यः नक्षत्रं बृहस्पतिः देवता आश्लेषा इत्याश्लेषाः नक्षत्रं सर्पाः देवता मघाः नक्षत्रं पितरः देवता फल्गुनी इति नक्षत्रम् अर्यमा देवता फल्गुनी इति नक्षत्रं भगः देवता हस्तः नक्षत्रं सविता देवता चित्रा नक्षत्रम् इन्द्रः देवता स्वाति नक्षत्रं वायुः देवता विशाखे इति विशाखे नक्षत्रम् इंद्राग्नि इति इंद्र अग्नि देवता अनुराधा इत्यनुराधाः नक्षत्रं मित्रः देवता रोहिणी नक्षत्रं इंद्रः देवता विचृता विति विचृतौ नक्षत्रं पितरः देवता अषाढाः नक्षत्रम् आपः देवता अषाढाः नक्षत्रं विश्वे देवाः देवता श्रोणा नक्षत्रं विष्णुः देवता
श्रविष्ठाः नक्षत्रं वसवः देवता शतभिषगिति शताभिषक् नक्षत्रम् इन्द्रः देवता प्रोष्ठपदा इति प्रोष्ठपदाः नक्षत्रम् अजः एकपादित्येकापात् देवता प्रोष्ठपदा इति प्रोष्ठपदाः नक्षत्रम् अहिः बुद्धियः देवता रेवती नक्षत्रम् पूषा देवता अश्वयुजावित्यश्वायुजौ नक्षत्रम् अश्विनौ देवता अपभरणीरित्यपभरणीः नक्षत्रम् यमः देवता यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा पूर्णा पश्चात् यत् ते देवाः अदधुः।